श्रूयते सचराचरं हेतूनानेन कौन्तेय जगत्सुत्री वर्तते अवजानन्ति मां मूढा मानुषीं तानुमाश्रितं पुनः परं भावम् अज्ञानन्तो मम भूता महेश्वरम् मोघाशा मोघकर्माणो मोघा ज्ञानाविचेतसा रक्षांसिम् आसुरीं चैव प्रकृतिमोहिनीं श्रुते महात्मानास्तु मां पार्था देवं प्रकृतिमाश्रिता भजन्ति अनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्तस्यन्त च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तुरहं यज्ञा स्वधाहम् अहम् औषधं मन्त्रोऽहम् अहम् अवज्यम् अहम् अग्निरहं हुतम् पिताहम् अस्ति जगतो माता दाता पितामहः वेदयं विवित्रम् ओंकारऋग्सामय गतिव्रता गुरु साक्षी निवासा शरणं प्रभवा प्रलयस्थानं निधानां बीजम् अव्ययम् तपामि अहमहं वर्षं निगृह्णामि उत्सृजामि च मृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपापुता पापा यज्ञैरिष्ट्वा स्वगतिं प्रत्यन्ते ते पुण्यम् आसाद्य कृन्द्रलोकम् अश्नन्ति दिव्यान् विविधैव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणपुण्ये मृत्युलोकं विशन्ति एवं त्रैधर्मम् अनुपन्ना गतागतं कामकामा लभन्ते अनया चिन्तयन्तो मां ये जना प्रपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहं ये अपि अन्यदेवता भक्ता यजन्ति श्रद्धयान्विता तेऽपि मामेव कौन्तेया जयन्ति अविधिपूर्वकम् अहमि सर्वयज्ञानां भोक्ता च प्रभु एव च न तु मामभिजानन्ति तत्त्वेन तत्सन्ति चेत् यान्ति देवाव्रता देवान् पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतानि यान्ति मद्यपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपरीतं दश्नामि प्रयतात्मना यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धना संन्यासयोगयुक्तात्मा विमुक्तो मामुपश्यति समोहं सर्वभूतेषु नामे द्वेषोऽस्ति न प्रिया न ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजन्ते माम् अनन्यभाव साधुरेव समन्तव्य सम्यक् व्यवसति सा क्षिप्रं भवति धर्मात्मा शाश्वत शान्तिं निगच्छति कौन्तेय जानीहि नामे भक्त्या प्रणश्यति मां हि पार्थव्य प्राश्रिता ये अपि स्युः पापयोनया स्त्रियोगेश तथा शूद्रा ते अपि यान्ति परां गतिं किं पुनर्ब्रह्मान् पुण्या भक्ता राजर्षय तथा अन्त्यम् अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मम वेश्यसि युक्तेवम् आत्मानं मत्परायणा ॐ तत्सत् इति श्री भगवान वाच भुवेम महाबाहो शृणु मे परम वचम यमत्यन्तं प्रेमाणां वक्ष्यामि काम्यया न मे विदुः सुरगणां प्रभं वा महर्षयः अहमादिदेवानां महेशानां च सर्वशः यो मामर्जुमर्दानि च वेति लोकमहेश्वरम् असमूढा समर्थेषु सर्वपापो प्रमुच्यते बुद्धिज्ञानसन्मोहं क्षमा सत्यं कर्मं दशं सुखं दुःखं भवो भाव भय चावभयं च अहिंसा समता दृष्टिः तोपदान यशोदश भवन्ति भावभूतानां मत् ये प्रतिकृता महर्षय सप्तपूर्वे चन्वारो मनवस्तता मद्भावा मानसा जाता येषा लोकिमा प्रजा एतां विभूतियोगं च ममं यो वेति तत्त्वतः सर्वकम्पेन योगेन युज्यते नाथ संशयः अहं सर्वस्य प्रभवः मत् सर्वप्रवर्तते इति मत्वा भजन्ते मां बुद्ध्वा मामसिद्धिमन्तः मदितामिद प्राणानां बोधयन्ते परस्परं नित्यं तुष्यन्ति च रमन्ति च तेष सत्ययुक्तानां भजन्ता प्रीतिपूर्वकं ददामि बुद्धयोगं ता येन मापुत्यान्ति ते
तेषामेनानुकम्पार्थ आत्मज्ञानं तमः नाशयामापद्भावस्तः ज्ञानदीपेन भासता। अर्जुन उवाच परं ब्रह्म परं धामं पवित्रं परं भगवान् पुरुषः शाश्वतदिव्यम् अधिदेवजं मुमुखम् आहस्मात् ऋषयः सर्वे दर्वषि नारदस्यथा असितो देवलोक्यः स स्वयं च विप्रीषिते सर्वमेत्रिकन्तमन्ये यन्मा वदसि केशव नाहि ते भगवन् भक्ति विदु देवा न दानवा स्वयं मे मात्मनात्मानं वेतं पुरुषं पुरुषोत्तम भूतभावन भूतेषु देवदेव जगत्पते वक्तमहर्षेषेण दिव्यारात्मभिव्यक्त्या याविर्भूतिर्लिलोकेन इवां तत्व्यापप्रतिष्ठिति कथं विद्यां योगिनं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु च नियुत्सि भगवन्मया विस्तीर्णात्मने योगं विभूतिं च जनार्दनं भूयं ततः तृप्तिः शृणुतो नास्ति निमित्तं श्रीभगवान् उवाच हन्ते कर्तिकस्यास्मै दिव्यात्मभूतया प्रदान्ते कुरुश्रेष्ठ नाथ सत्यो विस्तरस्य मे अहमात्मा कुण्डाकेश सर्वभूताशि स्थितिः अहमाविद्यश्च मध्यं च भूतनामन्त एव च आदित्यनामहानं विष्णुज्योतिषां रविरूयमानं मरीचितमूर्ध्मास्ति नक्षत्राणां शशि वेदानां सामदेशासि देवानामसि वासव इन्द्रायाणां मनश्चासि भूतनामास्त्रि चेतना रुद्राणां शङ्कश्चास्मि वेतो यक्षराक्षसकं वसूनां पावकामश्री मेरुशङ्करामं पुरोधन्तां च मुख्यं मा विधिपात बृहस्पतिं सेनानीनामं स्कन्दं सर्मास्त्रि सागरः महर्षीणां भृगुहरं गिरामस्य कमक्षरं याज्ञानां यज्ञोम्रं स्वास्त्राणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उष्वेशौ समाश्वानाः विद्धिमामृतोद्धम् ऐरावद्गजेन्द्राणां नाराणां नराधिपम् आयुधानमहं वज्रं धेनुमामिषि माकुधं प्रचनाशामि कन्दर्प सर्वमानस्मि वासुकी अनन्तशास्मि नगानां वरुणं यादहामहं पितृमाणस्य शास्मि यमाश्रयं तामहं बृहस्पतिर्षाणि दैत्यानां कालं कल्पतमहं मृगाणां च मृगेन्द्रं वैतन्यस्य पक्षिणां पवनपवादामास्त्रि रामशस्त्रिभ्रातमा यशाणां मक्रशासानि सोतसाम्रगी जाह्नवीः सर्वमाणान्वितश्च मध्ये च वामार्जुनम् अध्यमात्मविद्यानां वादं प्रवक्तामहम् अक्षराणामाकारोऽसि द्वन्द्वसामाक्षि च महीवाक्षय कालः धाताहं विश्वत्मुखः मृत्युं सर्वहर्षाणाम् उद्भवभविष्यातं कीर्तिशीर्वक्षनीर्नरीणानां स्मृतिमेघाक्षिते क्षमा उत्सास्ता सामाग्नि गायत्री छन्तिसामः मासनां मार्गशीर्षोऽहं ऋतनां कुसुमाकरः धूतं छलत्मामासि तेजस्ये जाखिनामहं योजस्वी व्यामसोऽयंसि सत्त्वं सत्त्वतमामहं कृष्णा वासुदेशोनि पाण्डवान् धनञ्जय मुनीनां व्यासः कवीनामुषान् कविः दण्डोदमेतामिश्री नीतिस्मि जगतिस्मात् मौनं च मासि ज्ञानं ज्ञानमात्महम् यद्यपि सर्वभूतानां बीजं तदहमर्जुनं न तदस्तनि विना व्यस्तानां मया भूतं चराचरं नमस्तोऽसि मम दिव्यानां भूतीनां परन्तप एष दृश्येतः प्रोक्तः भूतेस्तरो माया यद्यपि भूततत्त्वं शिन्दभूचति मे च तत्वेगाक्षं त्वं मम तेजसोऽशं भव तेन की ज्ञाने त्यातेन तर्वार्जुन दृष्टव्यामापि किस्सन्तम् येन कोशेन स्थिति जगत् इति श्रीमद्भगवद्गीता उपनिषद् ब्रह्मविद्या योगशास्त्रे श्रीकृष्ण संवादे विविधयोगिनां दशमोऽध्यायः। अर्जुन उवाच मद्गृहाय परमं गुह्यम् अध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाभ्ययो हि भूतानां श्रुतो विस्तरशो मया तत्त्वकमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतद्विदित्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ईश्वरं पुरुषोत्तमं मन्यसे यदि तच्चख्यं मया दृष्टमिति प्रभो योगेश्वर ततो मे त्वं दर्शयामात्मव्ययम्
श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यदित्तान् वसून् रुद्रान् रश्मिस्नौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चर्याणि भारत इहैकसं जगत्कृत्स्नं पश्याद्या सचराचरं मम देहे गुडाकेश यच्चान्यद् द्रष्टुमिच्छसि न त्वं मां शक्यसे दृष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे रोगमेश्वरम् सञ्जय उवाच एवमुक्तो ततो राजन् महायोगेश्वरो हरिदास्यामवात्सपार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोदितायुधं दिव्यमाल्यवरधरं दिव्यागन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगापदुत्थिता यदि भातसदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकसं जगत्कृत्स्नं प्रविभक्तम् अनेकदा अपश्यदेव देवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टो हृष्टरोमः धनञ्जय प्रणम्य शिरसा देवां कृताञ्जलिरभ्यासत अर्जुनोवाच पश्यामि देवां तव देहदेहे सर्वां तथा भूतविशेषसङ्घान् ब्रह्माणमीश कमलासनं स ऋषींश सर्वानुर्गांश दिव्याम् अनेकबाहोदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिहं तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षान् समन्तादीप्तनलाकाद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यमनन्तबाहुशूर्यनेत्रं पश्यामि त्वां दीप्तहुतासवक्त्रं स्वतेजसा विश्वमिदं तपतं द्वावा पृथिव्योरिदमन्तरं ये व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्लवतितं महात्माम् आमीहि त्वां सोरसङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वास्त्वे त्वां महर्षिसिद्धसङ्गाः स्तुवन्ति स्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्य वशवो ये च साधि विश्वेश्विनौ मारुतशोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते तां विस्मितश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुरूपादं बहूदरं बहुदंष्ट्राकलां दृष्ट्वा लोका प्रव्यथितस्तथाहं नवस्पृशं दीप्तमनेकवर्णं व्यतताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितन्तरात्मा धृतिं न विन्दामि शमं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो नलानि नलभे च शर्मा प्रसीद देवेश जगन्निवास आमीहि त्वां धृतराष्ट्रस्य पुत्रः सर्वे सहैव वरफलसङ्गैः भीष्मो द्रोणसूतपुत्रस्तथासु सहात्मतीर्येऽपि योधैः मुख्यैः वक्त्राणि मे त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितिरुत्तमाख्यैः यथा नदीनां बहुवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राणभिज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगा लीलीयसे ग्रसमानसमन्ता लोकान् समग्रान् वदने ज्वलद्भिः तेजोभिराभौर्यजगत् समग्रं भासस्तवोग्राः प्रतपन्ति विष्णु आख्यायि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवामवाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच
कालोऽस्मि लोकक्षयकृत् प्रवृत्तो लोकान् समाहर्तुं निह प्रवृत्ता ऋतेऽपि त्वां न भविष्यन्ति सर्वे यव्यस्थिता प्रत्यनिकेषु योधा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समग्रान् मय्यैव तेने भवभक्ता पूर्वं निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा यानपि योद्धवीरान् मया हतं सञ्जहिमानुतिष्ठ युध्यस्व चेतसि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमान किरीटी नमस्कृत्वा भूयैव कृत्स्नं स गद्गदं भीतभीतः प्रणम्य अर्जुनोवाच स्थाने ऋषिकेश तव प्रकृत्या जगत्प्ररुष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घा कस्माच्च तानि नमने महात्मा गरीयसे ब्राह्मणोऽप्याधिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सतसतत्परं यत् त्वमादिदेव पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानं वेदास्य वेद्यं च परं च धाम त्वया कृतं विश्वमनन्तरूपं वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्व सखेति मत्वा प्रसवज्ञदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासात्मसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युतत्समक्षं तच्छामि त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरून् गरीयान् न त्वत्समोऽस्त्यभिद्यते कुतोऽन्यो लोकत्रयप्यप्रभृतापभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमेध्यं पितैव पुत्रस्य सखेव सख्यो प्रिया प्रियायार्हसि देव सोढुम् अदृष्ट्वा पूर्वं हृष्टोऽस्मि दृष्ट्वा भयेन चाप्यवित्रं मनो मे तदेव मे दर्शयैव रूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ति श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन दृष्ट्वा पूर्वं न हि न वेदयज्ञेन न दानेन च क्रियाभिर्न तपोभिरुग्रैः एवं रूपा शक्यहं नरलोके दृष्ट्वा तदन्येन कुरु प्रवीरा माते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिद्रं ममेदं व्यपीतभिपित्रं महापुनस्त्वं तदेव मे रूपमिदं प्रपश्य अर्जुनोवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूया आश्वासयामास भीनजयेनं भूत्वा पुनः सौम्य स्वपुर्महात्मा अर्जुनोवाच दृष्ट्वेमं सुजनं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृद्धः सचेता प्रकृतिं गता श्रीभगवानुवाच सुदर्शमिदं रूपं दृष्ट्वा मानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेद न तपसा न दानेन चेजय शक्य एवं विदो दृष्टुं दृष्टवानसि मां यथा भक्त्या त्वनया शक्या अहमेवं विदोऽर्जुन ज्ञातुं दृष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्मकृत् मत्परमो मद्भक्तः सर्ववर्जितः निर्भयं सर्वभूतेषु यः मामेव पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे
श्रीकृष्णार्जुन संवादे विश्वरूप योगो नाम एकादशोऽध्यायः। अथ अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां परुपासते ये चापि अक्षरम् अव्यक्तं तेषां के योगवृत्तमा। श्रीभगवान् उवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धापूर्वकैतस्ते मे युक्ता तममता। ये तु अक्षरम् अनिर्देश्यम् अव्यक्तं परिपासते सर्वत्रागम् अचिन्त्यं च कुटास्थम् अचलं ध्रुवं सन्नियम्येन्द्रिये ग्रामं सर्वत्र संबुद्धया ते प्रप्नुवन्ति मामेव सर्वभूताहिते रथा। क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। येऽपि सर्वाणि कर्माणि मयि सन्न्यसमत्परा अनन्येन योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्रिता मृत्युसंसारसागरात् भवामि न चिरात् पार्थां मय्यावेशितचेतसाम्। मय्येवामन आदस्व मयि बुद्धिं निवेशय निवशिष्यसि मयि एव अतः ऊर्ध्वं न संशय। अतः चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो माम् इच्छापुतं धनञ्जय। अभ्यासेऽपि असमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् कृत्यं निवाप्स्यसि। अतिथेदपि आसक्तोऽसि कर्तुं मद्योगमाश्रिता सर्वकर्मफलात्यागं तथा कुरु यथात्मवान्। श्रेयो हि ज्ञानम् अभ्यास ज्ञाननाध्यानं विशेष्यते ध्यानात् कर्मफलात्यागस्त्यागश्चाद्यनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रीकरण एव च निर्मणो अहङ्कारः क्रमदिशा सुखाशमी सन्तुष्टो सततं योगी यतात्मा दृढनिश्चय मयि अर्पिता मनो बुद्धिर्यो मद्भक्त्या समर्प्रिया यस्मान्नोद्विजते लोको लोकान्नोद्विजते च या हर्षं भयोद्वेगैर्मुक्तया स च मे प्रिया अनपेक्षा शुचिर्दक्षा उदासीनो गता व्यथा सर्वारम्भा परित्यागी यो मद्भक्तः स मे प्रिया यो न हर्षति न द्वेषति न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् या स मे प्रिया समशत्रौ च मित्रे च तथा मानपमानयो शीतोष्ण सुखा दुःखेषु समसङ्गविवर्जिता तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरा ये तु धर्मामृतं यदं युक्त यथोक्तं परुपासते श्रद्धादानमता मत्परमा भक्तस्तु ते अतीव मे प्रिया। ओम तत्सत् इति श्रीमद्भागवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भक्ति योगो द्वादशोऽध्यायः अथ त्रयोदशोऽध्यायः। अर्जुन उवाच प्रकृतिं पुरुषं चैवं क्षेत्रं क्षेत्रज्ञम् एव च एतद्वेदितुम् इच्छामि ज्ञायं ज्ञेयं च केशव। श्रीभगवान् च उवाच इदं शरीरं कौन्तेय क्षेत्रम् इत्यभिधीयते एतद्यो वेदितं परमो क्षेत्रज्ञ इति तद्विदा क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञो ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रोपदेश्च एव हेतुमद्भिर्विनिश्चिता महाभूतानि अहङ्कारो बुद्धिरव्यक्तम् एव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरा इच्छद्वेष सुखं दुःखं सङ्घास्तस्तेतना धृतिर् एतत् क्षेत्रं समासेन सा विकारम् उदाहृतम् अमानि त्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् असक्तिरनभिवशमङ्गा
पुत्रदारागृहादिषु नित्यं च समाचित्ततमम् इष्टानि सोपादिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तादेशसेवित्वम् अयातिर्जनसंसिद्धि सदि अध्यात्मज्ञान नित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यत् अतोऽन्यथा ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ञात्मम् अमृतम् अश्नुते अनादिमत्परं ब्रह्म नासक्तन् अनाशत् उच्यते सर्वथा पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वथा श्रुतिमल्लोके सर्वम् अवृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियाविवर्जितम् आसक्तं सर्वभ्रेश्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् आचरं चरम् एव च सूक्ष्ममत्वता वात्तत् अविज्ञानं ज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तम् एव च स्थितं भूतभृते च तज्ज्ञेयं कृष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसा परम् उच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य स्थितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासता मद्भक्ता एतद्विज्ञाय मद्भावो योऽपपद्यते प्रकृतिं पुरुषं चैव विद्धि अनादिभावपि विकामश्च गुणांश्च एव विद्धि प्रकृतिसम्भवान् कार्यकारण कृतवृत्ते हेतु प्रकृति उच्यते पुरुषः सुख दुःखानां भोक्तवृत्ते हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणां गुणासङ्गो अस्य असद्योनिजन्मसु उपदृष्टानुमन्ता च भर्ता भोक्ता महेश्वरा परमात्मेति चापि उक्तो देहेऽस्मिन् पुरुषः परः या एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचित् आत्मानम् आत्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये तु एवम् अज्ञानता श्रुतवान्यभ्युपासते ते अपि चातितरन्ति एव मृत्युं श्रुतिपरायणा यावत् सञ्जयते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतऋषभा समं सर्वेषु भूतेषु तिष्ठानं परमेश्वरं विना यत्सु अविनाश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समावस्थितम् ईश्वरं नाहिनस्ति आत्मनात्मानं ततो याति परां गतिम् प्रकृतिरेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकातरं स पश्यति यदा भूता पृथग्भावम् एकस्थम् अनुपश्यति तथा एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान् निर्गुणात्वात् परमात्मव्यम् अव्ययात् शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् अक्षयं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयति एकः कृष्णं लोकम् इमं रवि क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञोरेवम् अन्तरं ज्ञानचक्षुषा भूता प्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे क्षेत्रज्ञ विभव योगो नमो त्रयोदशोऽध्याय। प्रवक्ष्यामि ज्ञानं ज्ञानम् उत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमिहो गता इदं ज्ञानमुपाश्रित्य ममाश्राद्धर्यमागताः सर्गेऽपि नोपजायन्ते प्रलये नाव्यथन्ति च मम योनिर्महद्ब्रह्मा तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तया सम्भवन्ति तस्मात् ब्रह्म महद्योनिरहं बीजप्रजापिता
सत्वं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशं वनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन जानक रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्वं सुखे संजयति रजकर्माणि भारत ज्ञानावर्त्यत्तु तमः प्रमाद संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तथा यदा तद्विद्या विवृद्धिं सत्वम् इत्युत लोभप्रवृत्तिरारम्भ कर्माणामाशमाश्रुः रजसी तानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तस्मै एव तानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहवृत् तदोत्तं विदां लोकान् अमालान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनस्तमसि मूढायोनिषु जायते कर्मण सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानतमसः फलं सत्त्वात् संजयते ज्ञानं राजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थ मध्ये तिष्ठन्ति राजस जज्ञाय गुणवृत्तिस्थ अधो गच्छन्ति तामस नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं विद्धि मद्भावं सोऽधिगच्छति गुणानेतनतीन्यत्रिन् देहि देहसमुद्भवान् जन्म मृत्युजरा व्याधि दुःखैर्विमुक्तो मृतं अश्नुते अर्जुन उवाच कैर्लिङ्गस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं शैतान् त्रीन् गुणान् अवितर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि नान्यवृत्तानि काङ्क्षति उदासीनो वदासीनो गुणे यो न विचाल्यते गुणवतन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखे स्वस्था समलोष्टाश्मकाञ्चन तुल्यप्रियप्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यो मित्रार्युकाशयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणाः समतीत्येतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिसुखस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्थोऽध्यायः अथ पञ्चदशोऽध्यायः श्रीभगवान् उवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुराद्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतस्तस्य शाखा गुणा प्रवृद्धा विषयो प्रवाला अधश्च मूलानि अनुसन्ततानि कर्माणुबन्धीनि मनुष्यलोके न रूपं न तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलं वसङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गितव्यं यत्र प्रगन्नानि वदन्ति भूया तमेव चाद्यं पुरुषं प्रपद्ये यत प्रवृत्ति प्रवृत्ता पुराणी निर्माणमोहाजितसङ्गदोषाध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्मुक्तः सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमभूयं तत् न तद्भासयते सूर्यो न शशाङ्को न पावका यत्तत्त्वानि निवर्तन्ते तथा मा परमं मम ममेवांशो जीवलोके भूतजीवसनातना मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चापुत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशया श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते
उत्क्रमन्तं सितं वापि भूल्यानां वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो ह्यभ्युत्थातनो नैनं पश्यन्ति चेतसा यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्तः पचामात्म्यानं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः कृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तविवेद च माम् द्वाविमौ पुरुषौ लोके शरश्चाक्षर एव च शरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमा पुरुषस्त्वन्य परमात्मेयो धारत यो लोकत्रयमाविश्य बिभर्त्याव्यईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमातोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गोयतमं शास्त्रम् इदमुक्तं मया नघ एतद् भूत्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः अभयं सत्त्वसंशुद्धि ज्ञानयोगी व्यवस्थिति दानं दमश्च यज्ञश्च स्वाध्यायस्त आर्जवम् अहिंसा सत्यकं क्रोधं त्यागं शान्तुपरिशीलं दयाभूतेषु वोलोलुप्तं मार्दं वीराचापलं तेजक्षमा धृतिः शौचम् अहोद्रो नातिमानिता भवन्ति सम्पदं देवी अभिजातस्व भारत दम्भो दर्पो मिनानस्य क्रोधः पारुष्येण च अज्ञानं जाभिताजस्य पार्थ सम्पदमासुरीं देवी सम्पत्तिमोक्षाय निबन्धायासि मता मा शुजः स्वयं तं देवी अभिजातोऽसि पाण्डव द्वौ भूत्सर्गो लोकेऽस्मिन् देव आसुर एव च देवविस्तरश प्रोक्तः आसुरपार्थो मे शृणु प्रवृत्ति च निवृत्ति च जनान् विदुस्तासुराः न शौचं नापि चाचारा न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगद्घोरनीश्वरम् अपरस्परसम्भूतं किमन्कात्मा हेतुकम् एतां दृष्टिमविष्टभ्यं नष्टा मानोलबुद्धयं प्रभन्नत्वकर्माणं क्षयाय जगोति हिता कामावश्चित्रिदुष्पुरं दभ्यमानवादिवन्ता मोहादग्निविवहान् सद्राहानं प्रवृन्तेषु चित्रुवा चिन्तामापरिमेयां च प्रलयां पान्तुमाप्राशिता कामभोगभोगपरा एतादिवते निश्चिता आशापाशा चतुर्विधा कामक्रोधपरायणा इर्हन्ति कामभोगाथा अनायते सर्वश्चायान् इदं मध्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असो मे हतः शत्रु हनिष्ये चापरानपि ईश्वरो महं भोगी सिद्धोऽहं बलवान् सुखी आड्योभिजन्मनाखस्मि कोऽन्यस्ति सदिशो मया यक्षिदासास्मि मोदिष्य इत्यज्ञानं मोहिता अनेकचित्तवृन्भ्रान्ता मोहजालसमावृता प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता सत्त्वब्धा धनामानविदान्विता यजन्ते मां यज्ञते दम्भेनाधिपूर्वकम् अहङ्कारं बलं दर्पं कामक्रोधं च संशिता मामात्परदेहेषु प्रदिश्यन्तो भयसूयकः तानः दिशिन्तं पुरान् संसारेषु नराधमान् क्षिप्या जश्मशुभान् आसुरेषु योनिषि
आसुरीं योनिमापन्ना मूढा जन्मनि जन्मार्जन मापप्रावेऽपि कौन्तेये ततो याध्यत्मा गतिं त्रिविधिं नस्करेदं द्वारं नानम् आत्मनं कामक्रोधस्था लोभ तस्तादयते यज्यते एतर्मुक्त कौन्तेय तमोदोर्भुलिस्तनिर्भिरः आचर्यतात्मनं श्रेय ततो याति पराङ्गतिं यः शास्त्रविधि मृत्युसृज्य वर्णते कामकारतः न स समृद्धि वाप्नोति न सुखं परां गतिं तस्यामस्त्रेण प्रणानं ते कार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहांसि इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे देवासुर संपत्ति भाग योगो नाम षष्ठोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धयान्विता तेषां निष्ठा तु का कृष्ण सत्त्वम् अहो रजस्तमः। श्रीभगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वना रूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यश्रद्धा सा एव सा यजन्ते सात्विका देवान् यक्षराक्षांसि राजसा प्रेतान् भूतागणां चान्य यजन्ते तामसा जनाः। अशास्त्राविहितं घोरं तप्यन्ते ये तपोजना दम्भाहङ्कारसंयुक्ता कामरागबलान्विता कर्षयन्ता शरीरास्थं भूतग्रामम् अचेतसा मां च व्यन्तां शरीरास्थं तान् विद्धि आसुरनिश्चयान्। आहारास्तु अपि सर्वस्य त्रिविधो भवति प्रिया यज्ञस्तपस्तथा दानं तेषां भेदम् इमां शृणु। आयु सत्त्वबलारोग्य सुख प्रीति विवर्धना रसास्निग्धास्तिरा हृदया आहारा सात्विका प्रिया कटु अम्ला लवणति उष्ण तीक्ष्ण रुक्ष विदाहिना आहारा राजसश्रेष्ठा दुःख शोकमया प्रदा यातायामन् गतारसं पुति पर्युक्षितं च यत् उत्तिष्ठम् अपि चामेध्यं भोजनं तामसं प्रियम् आप्लाक्षिर्भिर्यज्ञो द्विधिदिष्टो युज्यते यस्त्वयम् एवेति मनः समाधाय स सात्विका अभिसन्धस्य तु फलं ब्रह्मार्थमपि चैव यत् युज्यते भरता श्रेष्ठा तं यज्ञं विधिराजसं विधिहीनम् अश्रेष्ठानं मन्त्रहीनम् अदक्षिणं श्रद्धाविहारितं यज्ञं तामसं परिचक्षते देवद्विजा गुरु प्रज्ञा पूजानं शोचनम् अर्जवम् ब्रह्मचर्यमहिंसा च शरीरं तप उच्यते अनुद्वेगाकरं वाक्यं सत्यं प्रियाहितं च यत् स्वाध्यायाभ्यासानं चैव मानमयं तप उच्यते मनः प्रसादा सौम्यत्वं मौनम् आत्मा विनिग्रह भाव संसुद्धिरिति एतत् तपो मानसम् उच्यते। श्रद्धया पराय तप्तं तपस्तत्त्रिविधं नरे अफलाक्षेभिर्युक्ते सात्विकीं परिचक्षते सत्कारामानपूजार्थं तपोदम्भेन चैव यत् क्रियते तद् इह प्रोक्तं राजसं चलम् अध्रुवं मूढाग्रहणात्मनो यत् पीडाय क्रियते तपा परसयोऽसदानर्थं वा तत्तामसम् उदाहितं दात्वयम् इति यद्दानं दीयते अनुपाकारिणे देशकाले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारणार्थं फलम् उद्देश्य वा पुनः दीयते च परिलक्षितं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानम् अपरत्रेभ्यश्च दीयते असत्कृतम् अव्यज्ञातं तत्तामसम् उदाहितम्। ॐ तत्सत् इति निर्देशो ब्रह्माणस्य त्रिविधा स्मृता ब्रह्माणस्तेन वेदश्च यज्ञश्च विहिता पुरा तस्माद् ॐ उदाहृत्य यज्ञदानतपक्रिया प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तद् इति अनभिसन्धाया फलं यज्ञतपक्रिया दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सद् इति एतत् प्रयुज्यते प्रशस्ते
प्रशस्ते कर्मणि तथा सज्जद्भावार्था युज्यते यज्ञे तपसि दाने च स्थिते सत् इति चोच्यते कर्म चैव तदर्थीयं सत् इति वाभिधीयते अश्रद्धया युक्तं दत्तं तपस्तप्तं कृतं च यत् असत् इति उच्यते पार्था न च तत् प्रयते नो इह सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगाश्चष्टे श्री कृष्ण अर्जुन संवादे सप्तदशो अध्याय। सस्य महाबाहो तत्त्वमिच्छामि वेदित्वं तस्य श्री भगवान उवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याजं दोषवतीत्येक कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्मा न त्याजमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुष व्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्मा न त्याजं कार्यमेव यत् यज्ञोदानतपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तृत्वनीति मे पाथ निश्चितं मतमे मतः नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहतस्य परित्यागस्तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः न दृष्ट्यस अकुशलं कर्म कुशलेनानुसज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशय न हि देहभृतः शक्यं त्यक्तुं कर्माणि चेतस यस्तु कर्मफलत्यागी स त्यागेतभिधीयते अनिष्टमिष्टमिष्टं च त्रिविधिं कर्मणः फलं भवत्यत्यागिं प्रीत्य न तु संशिन्य क्वचित् पंचचिन्त्यं महाबाहो कारणानि निबोधमय सांख्ये कृतान्ते प्रोक्तानि सिद्धि सर्वकर्मणाम् अधिष्ठानं तथा कर्ता कारणं च पृथग्विधं विविधश्च पृथक् चैव चिष्टा दैवं चैवात्र पञ्चमम् शरीरवान्मनोभियत् कर्म पारभते नरा नायं यावाप्रीतं वा पञ्चते तेष हेतव तत्रैवं सति कृतारम् आत्मानं केवलं तु य पश्यति कृता बुद्धित्वानं न पश्यति दुर्मतिः यस्य न कृतेन भावो बुद्धिर्यस्य न लिप्यते हत्वापि सर्वान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधा कर्मसङ्गः ज्ञानं कर्म च कर्ता च त्रिविधे गुणभेदतः प्रोच्यते गुणसङ्ख्याने शृणमपि सर्वभूतेषु येनैकं भावमव्ययममीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्तेन तु यज्ञानं नानाभावं पृथक्तदां वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृष्णवदेकस्मिन् कार्ये सक्तं हेतुकम् अथवार्थवदेत् अल्पं च तत्तामसमुदारतम् नियतं सङ्गरहितं अराग्यद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु काम्पेषुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासां तद्राजसमुदारतम् अनुबन्धं क्षयं हिंसा ननपेक्ष च पौरुषं मोहादार्यभते कर्म यत्तत् तामसमुच्यते मुक्तसङ्गो न हमवादी धृत्य उत्साहसंवृताः सिद्ध्या सिद्ध्यो निर्विकाराः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सो लुब्धो हिंसात्मको शुचि हर्षशोकनाविता कर्ता राजस परिकीर्तितः अयुक्त प्रकृतस्तब्धस्थाशो नैष्कृतो लशः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तं च कार्यकार्यभयाभये बन्धमोक्षं च य वेत्ति बुद्धिः सा पार्थ सात्विकी
यया धर्मम धर्मं च कार्यं चाकार्यमेव च आ- अधर्मं धर्ममिति वा मन्यते तामसावृता सर्वतां विपरीतं च बुद्धिः सा पार्थ तामसी द्वितीया यया धारयते मनः प्राणेन्द्रियक्रिया योगिना व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मं कामार्थां धार्यतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुच्यन्ति दुर्मेध धृतिः सा पार्थ तामसी सुखं बुद्धिदीनं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् रमते यत्र दुःखान्तं स निगच्छति यत्तदग्रे विषमेव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमेव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मना निद्रालस्य प्रमादोत्थं तत्तात् समोधारतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदिभिः स्यात् त्रिभिर्गुणैः ब्रह्मणा क्षत्रियविषं शूद्राणां च परन्तप कर्माणि प्रविभक्तानि प्रभाव प्रवृत्ते गुणैः शमोदमस्तपशौचं शान्तिरार्जवमेव च ज्ञानविज्ञानमासिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजोतीर्थाक्षां युद्धे चाप्यपलायनं दानं ईश्वरद्भवश्च छात्रं कर्म स्वभावजं ऋषिगुरक्ष वाणिज्यं वैश्यकर्म स्वभावजं परिचारित्यात्मकं बुद्धि स्वभावजं स्वे स्वे कर्मभिरता संसिद्धिं लभते नरः सर्वकर्मनिवर्तन्ते यथा विद्यते तच्छृणु यथा प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रियं स्वधर्मविगुणः परधर्मात् स्वनुष्ठिता स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भ हि दोषेण धूमेनाग्निरिवावृता असक्तबुद्धिः सर्वत्र चित्तात्मा विगतस्पृह नैष्कर्म्य सिद्धिं परमा सन्न्यासेधानि गच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानाय या परम् बुद्ध्या विशुद्धया युक्तो धैर्यात्मा नियम्याच्च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषोऽधस्य च विविक्तसेवी लघ्वासी यथा वाक्कायमानसना ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामक्रोधपरिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षसि समः सर्वेषु भूतेषु मद्भक्तिं लभते परं भक्त्या मामभिजानाति यावन्यस्मि तत्त्वतः ततो मां तत्त्वतो लब्ध्वा मिषते तदनन्तरं सर्वकर्माणि विमुक्तां सदा कुर्वान् मद्व्यापाश्रयः नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्तमत्परा बुद्धियोगमुपाश्रित्य मच्चित्ता सततं भव मच्चित्ता सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वम् अहङ्कारं न शोषसि विनाङ्क्षसि यदहङ्कारमाश्रित्य न योत्स्येति मन्यसे मिथ्येष व्यवसायस्ते ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणां कर्तुं नेच्छसि यन्मोहात् करिष्यवशोऽपि तत् ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठसि भ्रमणं सर्वभूतानि यन्त्रणानुदि मायया त्वमेव इच्छा सर्वभावेन भारत तत्प्रसादप्रमाशान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यं अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचा
इदं ति नाथपक्षाय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च य इदं परं गुह्यं मद्भक्त्वेषान्विधस्यति भक्तिमयी प्रकृतिं कृत्वा मामेव शतसंशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भवाति न च मे तस्मादन्यप्रियोत्तरो भुवि अध्यक्ष्यते च यैमं धर्म्यां संवादम् अवयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभालोकान् प्राप्नुयात् पुण्यकर्मणा कश्चिदिति श्रुतवान् पार्थ त्वैकाग्रेण चेतसा कश्चिदज्ञानसम्मोहः प्रणतस्ते धनञ्जय अर्जुनोवाच नष्टो मोहस्मृतिर्लब्ध्वा त्वत्प्रसादान्मज्याच्युतः स्थितोऽस्मि संगतैस्नेह कैषि वचनं तव अर्जुनोवाच इति अहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम् श्रुतम् अद्भुतं रोमहर्षणम् व्यास्य प्रसाद श्रुतवान् एतान् गुह्यानहं परं योगं योगेश्वरात् कृष्णः साक्षात् कथयता स्वयं राजन् संस्मृत्य संवादमिमम् अद्भुतं केशावर्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः तत्संस्मृत्य रूपमत्यद्भुत हरे विस्मयो मे वहान् राजन् प्रश्यामि च पुनः पुनः यत्र योगेश्वरो कृष्ण यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूते ध्रुवार्मतिर्निर्मय हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। ओम शांति शांति शांति। श्री कृष्ण अर्पणमस्तु।
10:30, 11, is that okay? You need to, because morning early is not possible.